ॐ देवीं वाचमजनयन्त देवाः तां विश्वरूपा पशवो वदन्ति वन्दे संस्कृतमातरम्। अस्मिन् श्रावणमासस्य शुभे सन्दर्भे आत्मीयेभ्यः देशवासिभ्यः सर्वेभ्यः संस्कृतसप्ताहस्य शुभकामनाः। आबहोः कालात् संस्कृतं भारतस्य भाषा अस्ति। भारतस्य ज्ञानं नाम संस्कृतं, भारतस्य चिन्तनं नाम संस्कृतं, भारतस्य विचारः नाम संस्कृतं। संस्कृतद्वारा भारतस्य पुनर्प्रतिष्ठापनं भवेत्, संस्कृतद्वारा भारतस्य ज्ञानस्य प्रसारः विश्वे सर्वत्र भवेत् इति चिन्तनम् अद्य प्रचलति। किमर्थं संस्कृतसप्ताहस्य आचरणं? तस्य पृष्ठभूमिः काचित् अस्ति। भारतेन 70 वर्षेभ्यः पूर्वं स्वातन्त्र्यं प्राप्तं। स्वातन्त्र्यप्राप्तेः 22 वर्षाणाम् अनन्तरं संस्कृतदिनस्य आचरणं करणीयम् इति केन्द्रसर्वकारेण चिन्तितम्। अतः 1969 मध्ये केन्द्रसर्वकारेण श्रावणपूर्णिमादिनं संस्कृतदिनम् इति घोषितं। भारतस्य भाषा संस्कृतं, भारतस्य चिन्तनं संस्कृतम्। आबहोः कालात् अत्रत्याः निवासिनः संस्कृतेन वाग्व्यवहारं कुर्वन्ति स्म। तादृशे भारते एकं दिनं संस्कृतदिनम् आचरणीयम् इति चिन्तनं। स्वराज्यप्राप्तेः समनन्तरमेव भारतस्य संविधानरचना अभवत्। संविधानरचना सन्दर्भे भारतस्य राजभाषा, भारतस्य जनभाषा संस्कृतं भवेत् इति चिन्तनम् आसीत्। डॉक्टर भीमराव अम्बेडकर प्रभृतयः नायकाः संस्कृतप्रस्तावस्य मण्डनमपि कृतवन्तः संविधानसभायां, परन्तु केनचित् कारणेन संस्कृतस्य स्थानं न प्राप्तं। संस्कृतं राजभाषा अपि नाभवत्, जनभाषा अपि नाभवत्। किमर्थम् इति प्रश्नः उदेति। 1999 मध्ये तत्कालीनकेन्द्रसर्वकारेण संस्कृतवर्षस्य आचरणं करणीयं 2000तमवर्षम् इति चिन्तितं, घोषितं। तदा आरभ्य तस्मिन् वर्षे देशस्य सर्वेषु अपि राज्येषु सहस्राधिकस्थानेषु अक्षरशः लक्षशः जनाः संस्कृतस्य आराधनां कृतवन्तः, संस्कृतवर्षस्य आचरणे भागं स्वीकृतवन्तः। तद् दृष्ट्वा केन्द्रसर्वकारेण चिन्तितं, भारतस्य या भाषा अस्ति एतस्याः भाषायाः विकासः भवेत्, जनाः संस्कृतस्य आधारेण चिन्तनं कुर्युः इति मत्वा वातावरणं दृष्ट्वा संस्कृतविषयकं केन्द्रसर्वकारेण तदनन्तरवर्षतः आरभ्य श्रावणमासस्य एकसप्ताहं संस्कृतसप्ताहत्वेन आचरणीयमिति घोषितं। ततः प्रभृति गत 16 वर्षेभ्यः निरन्तरं संस्कृतसप्ताहस्य आचरणं प्रचलति। संस्कृतसप्ताहसन्दर्भे विविधाः कार्यक्रमाः, नाटकानि, स्पर्धाः, जनाः सर्वत्र तत्र संस्कृतशृङ्खलाः इत्यादयः प्रचलन्ति। किमर्थम् एते सर्वेपि अंशाः इत्युक्ते संस्कृतस्य एक वातावरण वायुमण्डलं निर्माणं करणीयं। संस्कृतद्वारा जनानां मनसि संस्कृतविषये या भावना अस्ति, संस्कृतं कठिनं न, संस्कृतं सरलं, संस्कृतं सर्वेषां, संस्कृतमद्य अनिवार्यम् आवश्यकम् इत्यादि एतादृशानां विचाराणां प्रबोधनाय एतादृशाः कार्यक्रमाः प्रचलन्ति। अतः अद्य भारतस्य भाषा संस्कृतं, भारतीयाः जनाः संस्कृतम् इच्छन्ति। न केवलं वैदेशिकाः, न केवलं विदेशे विद्यमानाः, भारते विद्यमानाः अपि संस्कृतं पठेयुः, संस्कृतस्य उपासनां कुर्युः। संस्कृतद्वारा पुनः अस्माकं जीवनस्य चिन्तनस्य विकासः भवेत् इति चिन्तनं भारते इदानीं चलति। एतद् निमित्तं संस्कृतसप्ताहः। अस्मिन् वर्षे श्रावणमासस्य इदानीं शुभकाले वयं स्मः। श्रावणमासस्य उत्सवः सर्वत्र देशे प्रचलति। 4 दिनाङ्कतः आरभ्य 10 दिनाङ्कं यावत् संस्कृतसप्ताहस्य आचरणं वयं कुर्वन्तः स्मः। संस्कृतसप्ताहस्य सन्देशः कः? आनो भद्रा कृतवो यन्तु विश्वतः इति संस्कृतविचारधारा।
एषा एव भारतीयविचारधारा, हिन्दुत्वविचारधारा। वसुधैव कुटुम्बकम् इति चिन्तनं संस्कृतस्य चिन्तनं। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, संस्कृतस्य चिन्तनं। यत्र नार्यस्तु पूज्यन्ते तत्र रमन्ते देवताः। एतत् संस्कृतस्य चिन्तनं, संस्कृतविचारधारा। एषा विचारधारा भारते अस्ति, भारते आसीत्, भारते भविष्यति। यदि भारतस्य कल्याणं भवति, भारतस्य श्रेयो विकासः भवति, भारतस्य चिन्तनस्य विकासः भवति, भारतीयानाम् अस्माकं चिन्तनविकासद्वारा विश्वस्य चिन्तनविकासः, विश्ववाङ्मयस्य, विश्वकल्याणस्य विकासः संस्कृतद्वारा, भारतस्य द्वारा भवेत् इति विश्वं चिन्तयति। सहस्रवर्षेभ्यः पूर्वं किम् आसीत्? संस्कृतम् आसीत्, विश्वे आसीत्, भारते आसीत्, सर्वत्र आसीत्। तदा भारतं विश्वगुरुः आसीत्। धार्मिकक्षेत्रे, सांस्कृतिकक्षेत्रे, शिक्षाक्षेत्रे, राजनैतिकक्षेत्रे, भारतस्य सर्वेषु अपि क्षेत्रेषु संस्कृतम् आसीत्। यस्मिन् कालखण्डे संस्कृतम् आसीत् भारते, तदा भारतं विश्वगुरुः आसीत्। इदानीम् अपि स च कालः सन्निहितः अस्ति। जनाः वदन्तः सन्ति अग्रिमविंशतिवर्षानन्तरं संस्कृतं विश्वस्य भाषा भवेत्। अतः विश्वस्य 30 अधिकदेशेषु अद्य संस्कृतं जनाः पठन्तः सन्ति। भारतस्य कन्याकुमार्यां, कश्मीरे, अस्सां मध्ये, मणिपुरे, नागालैण्ड्, गुजरात् इत्यादि सर्वेषु अपि राज्येषु भारते संस्कृतस्य पठनं, पाठनं, प्रवचनम्, आराधना, संरक्षणं च क्रियते। के कुर्वन्तः सन्ति? संस्कृतकार्यकर्तारः, संस्कृतशिक्षकाः, संस्कृत अभिमानिनः, गृहिण्यः, बालाः, मातरः सर्वेपि मिलित्वा संस्कृतस्य पुनर्प्रतिष्ठापनाय प्रयतमानाः सन्ति। एतादृशानां त्यागशालिनां, समर्पितचित्तानां संस्कृतकार्यकर्तॄणां कारणेन अद्य संस्कृतं पुनरपि भारतस्य भाषा, भारतस्य मुख्यवाहिन्याम् इदानीं संस्कृतम् आगच्छत् अस्ति। संस्कृतद्वारा अद्य संस्कृतेः विकासः भवेत्, जीवनविकासः भवेत्, भारतस्य कल्याणं भवेत्। भारते या विचारधारा अस्ति, वयं सर्वे अपि समानाः, परस्परं भावयन्तः श्रेयः परम अवाप्स्यत इति गीताचार्यस्य यद् वाक्यमस्ति, एतस्य वाक्यस्य साकारीकरणं करणीयं चेत् संस्कृतद्वारा पुनरपि भारतस्य श्रेयो विकासः भवेत्, भारतराष्ट्रस्य विकासः भवेत्, व्यक्तित्वस्य विकासः भवेत्, समाजस्य विकासः भवेत्। एषः हिन्दुसमाजः, एषः भारतीयसमाजः सङ्घटितः समाजः भवेत्। अतः भारते विश्वकल्याणं निहितमस्ति। भारतीयानां चिन्तनस्य आधारेण पुनरपि भारतं भारतत्वेन प्रतिष्ठापनीयं। भारतं भारतत्वेन प्रतिष्ठापनीयं चेत् संस्कृतम् आवश्यकम्, आयुर्वेदः आवश्यकः, जीवनपद्धतिः अपेक्षिता, भारतस्य कुटुम्बव्यवस्थायाः पुनरुज्जीवनं करणीयम्। एवम् एतेषां सर्वेषाम् आधारेण पुनः वयं सर्वेपि सम्मिल्य भारतस्य विकासं कुर्मः। संस्कृतसप्ताहस्य उद्देशः अपि सः एव। विज्ञानं, तन्त्रज्ञानं, गणितशास्त्रम्, अर्थशास्त्रं, रसायनशास्त्रम्, आयुर्वेदशास्त्रं, कंप्यूटर् शास्त्रं, विविधानि शास्त्राणि सन्ति। संस्कृतमन्तरा किमपि नास्ति। अतः वेदः इत्युक्ते विज्ञानम्, उपनिषत् इत्युक्ते भारतस्य चिन्तनधारा, भगवद्गीता, रामायणं, महाभारतम् इत्युक्ते अस्माकं जीवनपद्धतिः। अतः भारतीयस्य जीवनपद्धतेः आधारः इत्युक्ते भारते विद्यमानज्ञानं, संस्कृतज्ञानं, वेदज्ञानं, उपनिषद्ज्ञानं, षड्दर्शनानि, 64 कलाः। किं नास्ति संस्कृते? सर्वम् अपि अस्ति। संस्कृतसप्ताहस्य आचरणद्वारा वयं पुनः भारतसमाजस्य, सङ्घटितसमाजस्य, विकसितसमाजस्य विकासं कर्तुम् उद्युक्ताः भवेम। तदर्थम् अस्मिन् शुभसन्दर्भे भवतां सर्वेषां समीपे सम्मुखे मम विनम्रं निवेदनम् अस्ति। वयं सर्वेपि मिलित्वा पुनरपि भारतस्य विकासं कुर्मः, विकसितभारतस्य दर्शनं कुर्मः। एताभ्यामेव द्वाभ्यां करणाभ्यां संस्कृतवाणीं श्रोष्यामः। एताभ्यामेव द्वाभ्यां नेत्राभ्यां संस्कृतस्य कलरवं सर्वत्र द्रक्ष्यामः। तन्निमित्तम् अस्माकं सर्वेषाम्
ಆತ್ಮಾನಂ ಸಂಸ್ಕೃತ ಕಾರ್ಯೆ ಭಾರತ ಮಾತು ಪದತಲೆ ಭಾರತ ಮಾತು ಸೇವಾ ಕಾರ್ಯೆ ಸಂಸ್ಕೃತ ಸೇವಾ ಕಾರ್ಯೆ ಸಮಾಜ ಸೇವಾ ಕಾರ್ಯೆ ವಿಶ್ವ ಕಲ್ಯಾಣಸ್ಯ ಕಾರ್ಯೆ ಆತ್ಮಾನಂ ಯೋಜಯಾಮಃ ಏಷಃ ಸಂಸ್ಕೃತ ಸಪ್ತಾಹಸ್ಯ ಸಂದೇಶಃ ಭವತು ಇತಿ ಮಮ ನಿವೇದನಂ.